सहस्राभिषेक पूजां प्रारम्भे सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रवान् स भूमिं विश्वदारुत्वम् अत्तरिष्टदशाङ्गुलं पुरुषये वेदकं सर्वं यद्भूतं यच्छवयम् उतामृतत्वशेषाः यदन्नेनातिरोहते एतावानुष्यमयम् अतो जाया किंच पुरुषः पादोऽश्यः पवात्मनः ततो विश्वन्याक्रामताम् साशनानुशरे अवेम् तस्मात् विराजजायताम् विराजादिपुरुषः स जातो अत्यरिष्टताम् पश्चात् भूमिमतो पुराम् यत्पुरुषेण हविषाम् देवाज्यम् ग्रीष्मादित्मशरद्गणिम् सप्ताशासन्त्रीलया त्रिसप्तसमिदग्रहा देवा यद्यज्ञधर्माणः वेदाहमेतं पुरुषं महन्तं आदित्यवर्णं तमसुभारयं सर्वाणि रूपाणि विचित्रवेदः ॐ निधनपदये नमः ॐ निधनपदान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ सर्वाय नमः ॐ सर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ ज्वलाय नमः ॐ ज्वललिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः ॐ एतस्य सोमस्य सर्वलिङ्गा स्वावैदेवानि मन्त्रं पवित्रं श्रीमन्त्रेण शिवलिङ्गं पवित्रं शब्दप्राणाकं सत्रेणे लोकाय चतुरन्ते प्राणान् गुहाशयान् नीता सप्तसप्तसमुद्रागिर्यस्तदमेम् अस्मद्दनन्ते सर्वरूपाः अदयचन्द्रघोषणयो रसाश्चाम् यदन्तरामचिन्नराजयाम्यम् ॐ अभिर्यततो नवतमानः यदा श्रोत्रज्ञामहि गोत्रार्यन्तेम् भूरितमाद्भवदेशानाम् प्रमादेत्नाम् ॐ सहनावतां सहनो भुनक्तां सवीरं करवावहैं तेजस्विनावधीतमस्तु मा विद्वेषावहैं ॐ शान्ति शान्ति शान्तिः सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु बसवन्नदुरेन्द्रकारुसनिये सरिसरियन्दवरहल्लमुरये भूपरान् जय मंगलम जय नमः पार्वती श्री मल्लिकार्जुन महाराज की जय बसवेश्वर महाराज की जय वीरभद्रेश्वर महाराज की जय राजराजेश्वरी माता की जय जय गुरुमंचाचार्य महाराज की जय जय मंगलम जय नमः पार्वती